श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणिकृतविधुः वलयीकृतवासुभिः भवो भवतु भोज्याय लीलाताण्डवपण्डितः। अद्य चिन्तनावसरः तेजोर्निरूपणम्। उष्णस्पर्शस्तेजसस्तु स्याद्रूपं शुक्लभास्वरम् इति कारकः। तेजसः उष्णस्पर्शवत्वं शुक्लभास्वररूपत्वं च स्यात् इति उक्तम्। तेजः निरूपयति उष्णः इति। तेजस् उष्णः, तेजः उष्णरूपः, उष्णत्वं वर्तते तत्र, उष्णस्पर्शोष्णोपि निरूपयति तत्र। उष्णत्वं स्पर्शनिष्ठः जातिविशेषः प्रत्यक्षसिद्धः। स्पर्शः अस्ति, स्पर्शे शीतत्वं वा उष्णत्वं वा अनुष्णाशीतत्वं वा जातिविशेषः भवन्ति। उष्णत्वं स्पर्शे तु प्रत्यक्षसिद्धः एव। यदा वयं वदामः उष्णं जलम् इत्यादिकं वदामः एव खलु, अतः प्रत्यक्षसिद्धः भवति। इत्थञ्च जन्य उष्णस्पर्शसमवायकारणतावच्छेदकं तेजस्त्वं जातिविशेषः तस्य परमाणुवृत्तित्वं जलत्वस्यैव अनुसन्धेयम्। यदा पृथिव्यां जले च यदा परमाणुवृत्तित्वं तदा गणकादिप्रवृत्तिवृत्तित्वं नित्यवृत्तित्वे कथम् अनित्यवृत्तित्वे कथम् इति अस्माभिः दृष्टं, तदेव अत्रापि परमाणुवृत्तित्वं जलत्वस्यैव अत्रापि तेजस्त्वेपि अनुसन्धेयम् अस्माभिः करणीयम्। यतः इत्थञ्च जन्य उष्णस्पर्शसमवायकारणतावच्छेदकं तेजस्त्वं जातिविशेषः। यदा गणकादिप्रभृति जन्यमेव भवति, नित्येषु नित्यं भवति। अतः द्वयोः तत्र कथं करणीयम् इत्युक्ते सति तत्र वदति जन्य उष्णस्पर्शत्वावच्छिन्न समवायसम्बन्धावच्छिन्न कार्यता निरूपित कारणतः जन्यतेजसि वर्तते। जन्यतेजस्य तत्र जन्यतेजस्य जातिसिद्धिः भवति। तदेव जन्यतेजस्त्वावच्छिन्न समवायसम्बन्धावच्छिन्न कार्यता निरूपित तादात्म्यसम्बन्धावच्छिन्न कारणता वर्तते, परमाणुः वर्तते, तत्र वर्तते। तेन तेजस्य सिद्धिः अस्माकं भवति। यदा दृष्टम् अस्माभिः पृथिव्यां दृष्टं जले दृष्टं तद्वदेव अत्रापि अनुसन्धेयम् इत्युक्तम्। न च उष्णस्पर्शवत्वं चन्द्रकिरणादौ अज्ञातम् इति वाच्यम्। तेजः इत्युक्ते वयं किं चिन्तयामः? सूर्ये तेजः अस्ति, चन्द्रे तेजः अस्ति, वह्नौ तेजः अस्ति, सुवर्णं वा रजतं वा तेजः अस्ति, रत्ने वा मरकतमणौ वा तेजः अस्ति, एवमेव वयं चिन्तयामः खलु। अतः उष्णस्पर्शवत्वम् एव तेजसः लक्षणं भवेत् चेत् तदा चन्द्रकिरणादौ चन्द्रकिरणः अस्ति, चन्द्रकिरणे कदापि उष्णः अनुभूयते वा इत्युक्ते न अनुभूयते। तदा तत्र लक्षणम् अव्याप्तं खलु, चन्द्रः अपि तेजः एव खलु, तत्र तु उष्णत्वं नास्ति खलु। कथम् इत्युक्ते अव्याप्तं भवति खलु। अतः तत्रापि न वाच्यम्, एवं न चिन्तनीयम्। तत्रापि उष्णस्पर्शस्य सत्त्वात् चन्द्रे अपि उष्णस्पर्शस्य सत्त्वं वर्तते इत्युक्ते तत्र चन्द्रस्पर्शे अपि उष्णस्पर्शः वर्तते, उष्णस्पर्शस्य सत्त्वात् तत्रापि वर्तते चेत् कथं न प्रतीयते इति प्रश्नः भवति खलु। तदा वदति तदन्तःपादि जलस्पर्शेन अभिभवात् अग्रहः। दिवा सूर्यः अस्ति चेत् तस्य तेजेन उष्णः अनुभूयते अस्माभिः, रात्रौ सूर्यः न भवति, चन्द्रः भवति। अतः पर्यावरणे यदा उष्णं तत्र जलरूपेण तत्र वर्तते, तदन्तःपादि जलस्पर्शं चन्द्रकिरणेषु भवति। अतः तत्र उष्णत्वम् अग्रहः भवति, उष्णत्वं स्वीकार्यं न भवति, ग्रहणीयं न ग्राह्यते अस्माभिः, तत्र उष्णत्वं न ग्राह्यते। अतः तत्र चन्द्रकिरणेषु उष्णत्वं न प्रतीयते। एवमेव रत्नकिरणादौ यदि रत्नम् अस्ति तदा रक्तवर्णः भवति खलु, तत्र रक्तवर्णरत्नकिरणादौ अपि उष्णत्वं भवति वा? यदि मणयः सन्ति ते अपि तेजस्वरूपाः एव, तत्र उष्णत्वं दृश्यते वा? यदि स्पृशामः चन्द्रकान्तमणिं वा सूर्यकान्तमणिं वा रत्नमणिकिरणे वा या मरकतमणिकिरणे वा तत्र उष्णत्वं प्रतीयते वा अस्माभिः इत्युक्ते न भवति। अतः एवं रत्नकिरणादौ च तत्र पार्थिवस्पर्शेन तत्र पार्थिवत्वं अस्ति इति कारणात् पार्थिवस्पर्शेन तत्र उष्णत्वम् अभिभूतः भवति, अभिभवात् तत्र
न दृश्यते, तत्रापि अग्रहः भवति। अतः चक्षुः इन्द्रियम् अस्ति, चक्षुरिन्द्रिये तेजः वर्तते, तेजसः इन्द्रियं चक्षुः एव इति वदामः खलु। तदा चक्षुषि अस्माकम् उष्णः अनुभूयते वा, सर्वदा उष्णः, किञ्चित् व्याधिग्रस्तेषु तत्र अनुभूयते, किन्तु सर्वदा वर्तते वा, तत्र उष्णत्वं वर्तते वा इत्युक्ते कुत्रापि न भवति। चक्षुः इति यदि वयं वदामः कुड्यगतरन्ध्रम् इति वक्तुं शक्यते, वदामः, किन्तु इन्द्रियाणि अतीन्द्रियाणि भवन्ति, अन्तः भवति इन्द्रियाणि न कस्यापि दृष्टिपथम् आगच्छन्ति, तदा अतीन्द्रियाणि भवन्ति इति कारणात्। तदा चक्षुषि उष्णत्वं प्रतीयते वा इत्युक्ते तत्रापि अनुद्भूतत्वात् अग्रहः, उद्भूतरूपमेव प्रत्यक्षयोग्यं भवति, चक्षुषि अनुभूतत्वात् तत्रापि उष्णत्वं न प्रतीयते इति वदति। रूपम् इत्यादि यदा उष्णस्पर्शवत्वं तस्मिन् विषये उक्तं, तदनन्तरं शुक्लभास्वरं रूपम् इति उक्तं खलु। रूपम् इत्यादि इति तेजसः रूपं शुक्लभास्वरम् इति उक्तमस्ति। शुक्लभास्वरम् इत्युक्ते तेजसः रूपं वैश्वानरे मरकतकिरणादौ च पार्थिवरूपेण अभिभवात् शुक्लरूप अग्रहः इति वदति। वैश्वानरे इत्युक्ते वह्निः मरकतकिरणादौ मरकतमणेः किरणैश्च तत्र पार्थिवरूपमपि पार्थिवसङ्गात् पार्थिवभागसङ्गात् तत्र वैश्वानरे वा मरकतकिरणे वा पार्थिवरूपेण तस्य रूपस्य शुक्लरूपस्य अभिभवः भवति, अभिभूतः भवति इति कारणात् शुक्लरूपः तत्र न प्रतीयते। शुक्लरूपस्य भास्वरशुक्लरूपस्य तस्य अग्रहः भवति। यतः वह्निं यदि काष्ठेषु प्रदीपयामः, काष्ठः पृथिवीगतः खलु, पार्थिवतत्त्वं तत्र अस्ति खलु, तत्र यत्र काष्ठम् अस्ति तदनुसारेण वैश्वानरे अपि रूपं प्रतीयते। वैश्वानरे यदि वर्णौ पश्यामः, रक्तरूपमपि स्यात्, पीतरूपमपि स्यात्, नीलरूपमपि स्यात्, कदाचित् श्वेतरूपमपि स्यात्, एवं भवति। किन्तु भास्वरशुक्लरूपं केवलं प्रतीयते वा इत्युक्ते न प्रतीयते। तदेव मरकतकिरणादौ, मरकतमणि इत्युक्ते किञ्चित् नीलवर्णः इति वदन्ति, हरितवर्णः इति वदन्ति। यदि पश्यामः मरकतमणिनिभः स्यामः, भगवतः रूपवर्णे वर्तते। अतः यदि मरकतमणि हरितरूपं गृह्णामः या मरकतमणिनिरः स्यामः इत्युक्ते नीलरूपं गृह्णामः, तस्य किरणे किमर्थं शुक्लभास्वररूपं नास्ति, तत्र नीलरूपमेव भासते खलु इत्युक्ते तत्रापि पार्थिवरूपेण शुक्लरूपम् अभिभवः भवति, अतः न प्रतीयते। पार्थिवरूपे यः रूपः प्रतीयते तेन परकीयरूपेण अस्माकं प्रतीयते इति वयं स्वीकर्तुं शक्नुमः। अतः तद्रूप अग्राहे धर्मिणोऽपि चाक्षुषत्वं न स्यात् इति चेत् पूर्वपक्षः यदि द्रव्यस्य प्रत्यक्षं कथं भवति, द्रव्यस्य रूपं स्यादेव चेदेव खलु द्रव्यस्य रूपं प्रत्यक्षं भवति। यदि घटस्य रूपं नास्ति चेत् घटः प्रत्यक्षं भवति वा, पटस्य रूपं नास्ति चेत् पटः प्रत्यक्षं भवति वा, कस्यापि प्रत्यक्षार्थं रूपम् अपेक्षते खलु। यदि शुक्लभास्वररूपमेव न स्यात् तेजसि यत्र उक्तस्थानेषु, तदा तस्य प्रत्यक्षं कथं भवति, द्रव्यस्य प्रत्यक्षं, तेजसः द्रव्यस्य प्रत्यक्षं कथं भवति इति पूर्वपक्षस्य वादः। तथा सिद्धान्तवादी कथं वदति, अन्यदीयरूपेणैव धर्मिणो ग्रहसम्भवात् शङ्कस्यैव पित्तपीतिना इति। यदा पित्तस्य दोषेण, पित्तदोषः अस्ति कस्यचित्, पित्तदोषेण शुक्लः शङ्कः तस्य पीतवर्णेन प्रतीयते, किन्तु शङ्कः तु प्रतीयते खलु। यदि पीतवर्णेनैव शङ्कः तु तत्र प्रतीयते खलु, द्रव्यप्रत्यक्षं तत्र भवत्येव खलु, तथैव अत्रापि अन्यद् रूपं प्रत्यक्षार्थम् उद्भूतरूपम् अपेक्षते, उद्भूतस्वकीयरूपमेव अपेक्षते इति निर्बन्धः नास्ति। अन्यदेव रूपेणैव अस्य द्रव्यस्य प्रत्यक्षः स्यात्, अस्य धर्मिणः प्रत्यक्षः स्यात्। अत एव तत्र अन्यत्र रूपेण शुक्लभास्वररूपं नास्ति चेदपि वैश्वानरे वर्णौ तत्र अन्यरूपेण, तत्र शुक्लरूपस्य अभिभवात् अन्यरूपेण
तस्यापि प्रत्यक्षं स्यात् इति सिद्धान्तवादिनः समाधानम् आसीत्। मन्येषु शुक्लरूपं नाभिभूतं किन्तु तदीयं शुक्लत्वम् अभिभूतम् इत्यन्ये अन्ये के ते वदन्ति शुक्लरूपम् अभिभूयते इति न वदामः, शुक्लत्वजातिः एव अभिभूयते, अतः एवं भवति। शुक्लत्वजातिरेव तत्र न वर्तते, सम्पूर्णजातिरेव शुक्लत्वजातिरेव तत्र अभिभूयते इति तत्र नैमित्तिकं द्रवत्वं तु नित्यतादि च पूर्ववत् इत्युक्ते किञ्चित् स्पेलिङ्ग् मिस्टेक्स् अस्ति। नैमित्तिकं द्रवत्वम् अस्माभिः दृष्टं पृथिव्यामपि अस्ति, भूतादिशास्त्रे इति पठितं, तदेव तेजसि इति सुवर्णादौ नैमित्तिकद्रवत्वं वर्तते। यतः सुवर्णम् अत्यन्त अङ्गसंयोगे द्रवत्वरूपेण भासते, अतः नैमित्तिकद्रवत्वं, सांसिद्धिकद्रवत्वं न, नैमित्तिकद्रवत्वं तु तत्र वर्तते इति। तद् नित्यतादि च पूर्ववत्, नित्यता नित्यरूपम् अनित्यरूपं परमाणुरूपं द्विणकादिप्रकृतादिरूपं तु पूर्ववत् इत्युक्ते यदा जले पृथिव्यां गृहीतं तथैव तद्वत् इति। नैमित्तिकम् इति सुवर्णादिरूपे तेजसि तत्सत्त्वात्, तेजसः सुवर्णादिरूपे तु नैमित्तिकद्रवत्वं वर्तते। न च नैमित्तिकद्रवत्वत्वं दहनादावव्याप्तं घृतादावधिव्याप्तम् इति वाच्यम्। यदि नैमित्तिकद्रवत्वम् अस्ति इति भवतः नैमित्तिकद्रवत्वं तेजसः लक्षणम् इति वदामः। नैमित्तिकद्रवत्वं दहनादौ तदपि तेजः एव खलु, दहनादौ नैमित्तिकद्रवत्वं वनो नैमित्तिकद्रवत्वम् अस्ति वा, नास्ति खलु, तत्र अव्याप्तमेव भवति खलु। तदेव घृतादौ पार्थिवसम्बन्धघृतादौ तु अतिव्याप्तं खलु, तेजसः लक्षणं तत्र पार्थिवलक्षणे पार्थिवभागे तु गच्छति खलु, अतः तत्र अतिव्याप्तम् इति न वाच्यम्। यतः तत्र कथं वदामः, पृथिव्यवृत्ति नैमित्तिकद्रवत्ववद् द्रव्यत्वसाक्षाद्व्याप्यजातुमत्वस्य विवक्षितत्वात् इति ग्रन्थकारेण उक्तं। किन्तु अस्माभिः यदि चिन्तनीयमस्ति चेत् पृथिवी अवृत्ति, यदा पृथिवी अवृत्ति इति वदामः, पृथिवीत्वजातिः घृतत्वजातौ पृथिव्याः अवृत्तिः नास्ति, पृथिव्याः वृत्तित्वमेव अस्ति। यदि पृथिवीत्वस्थाने यदा घटत्वादिकं स्थापयामः तत्र घटावृत्तिः इति वदामः, पटावृत्तिः इति वदामः, तदापि नैमित्तिकद्रवत्ववद्वृत्तिः तत्र वर्तते। तत्रापि द्रव्यत्वसाक्षाद्व्याप्यजातिमत्वस्य तत्र वक्तव्यम् आवश्यकं नास्ति, केवलं नैमित्तिकद्रवत्ववद्वृत्तिजातिमत्वम् इत्येव वक्तुम् अलं भवति। यतः तत्र द्रव्यत्व साक्षात् व्याप्यत्वम् इत्युक्ते साक्षात् व्याप्यत्वम् इत्युक्ते तत् व्याप्यत्वे सति तद्व्याप्य अव्यापकत्वम् इति। अत्र एवं बाधा नास्ति इति कारणात् पृथिव्यवृत्ति नैमित्तिकद्रवत्ववद्वृत्ति जातिमत्वस्य विवक्षितत्वात् तदेव अलं भवति लक्षणस्य। पूर्ववदिति जलस्येवेत्यर्थः, तथा हि तद्विविधं नित्यमनित्यं च, नित्यं परमाणुरूपं तदन्यत् अनित्यम् अवेवि च, तच्च त्रिधा शरीरेन्द्रियविषयभेदात् इति। यदा पृथिव्यां पठितं जले पठितं तदेव जलस्य इव अत्रापि स्वीकरणीयं। तद्विविधं तेजः अपि द्विविधं भवति, नित्यरूपेण नित्यानित्यरूपेण द्विविधं भवति। नित्यं तु परमाणुरूपेणैव भवति, अनित्यं तु द्विणकादिप्रभृतिः भवति, सः अवयवत्वेन अवयविभिः भवति। तच्च त्रिधा, पुनः सः अनित्यं तेजः शरीरेन्द्रियविषयभेदात् त्रिविधं भवति। अत्र शरीरम् अयोनिजम् एव, पृथिव्यामेव शरीरं योनिजं वा अयोनिजं वा इति भेदः वर्तते। जले वायौ अथ च तेजसि शरीरम् अयोनिजमेव भवति, योनिना न भवति। अतः तच्च सूर्यलोकादौ प्रसिद्धं, तच्च आदित्यलोके प्रसिद्धमिति तर्कसङ्ग्रहे अस्माभिः पठितमेव। अयोनिजम् एव तत्रापि वर्तते। अयोनिजं यदि शरीरं तेजसीयं शरीरं भवति, अन्यदा वायुवीयं शरीरं भवति, अतः अन्यदा जलीयं शरीरं भवति। शरीरं किमर्थं दत्तम्, उपभोगायतनं शरीरम् इति उक्तं खलु। तदा सति
तथा जलीयशरीरे तैजसशरीरे वायवीयशरीरे ते सुखदुःखादिकं ते कथं बुध्यन्ते इति सन्देहः। तत् सन्देहार्थमेव अग्रे ग्रन्थकारः वक्ष्यति। तत्र पार्थिवभाग उपष्ठम्भात् इति पार्थिवभागसंयुक्तमपि भवति। तेन कारणादेव तत्रापि उपभोगक्षमत्वं तत्र वर्तते इति उक्तं भवति। अतः पार्थिवः अस्ति चेत् पार्थिवशरीरमिति वक्तुं शक्यते खलु। किमर्थं तेजसशरीरमिति वक्तव्यमस्ति? तथा नास्ति। तेजसमेव तत्र प्राधान्यत्वात् तत्र समवायिकारणं तेजसशरीरस्य तेजः एव भवति, निमित्तकारणं पृथिवी भवति इति अस्माभिः स्वीकर्तव्यम् अस्ति तत्र इति तेजसशरीरनिरूपणम्। अतः नैमित्तिकं द्रवत्वं तु नित्यतादि च पूर्ववत् नैमित्तिकं द्रवत्वमपि तेजसः लक्षणं। सांसिद्धिकद्रवत्वं नैमित्तिकद्रवत्वम् अस्माभिः पठितमेव। नैमित्तिकद्रवत्वं पृथिव्यामपि अस्ति, कृपादिकेषु वर्तते, तेजसे अपि सुवर्णादिषु वर्तते। सुवर्णादिषु सुवर्णरजतम् इत्यादिषु वर्तते इति अस्माभिः पठितं। नित्यतादि च पूर्ववत् नित्यतादि च ये अस्माभिः चिन्तितमेव अस्ति। नित्यम् अनित्यं परमाणुरूपं गणकादिरूपं तु पूर्ववत् जडस्यैव इति स्वीकरणीयं। नैमित्तिकद्रवत्वम् इन्द्रियं नयनं वह्निः स्वर्णादिर्विषयो मतः। एवं नैमित्तिकद्रवत्वम् अस्माभिः दृष्टम् आसीत्। तदनन्तरं शरीरं तु दृष्टम् आसीत्। नैमित्तिकद्रवत्वं च नित्यता च पूर्ववत् इन्द्रियं नयनं वह्निः स्वर्णादिर्विषयो मतः। अत्र यो विशेषः तमाह इन्द्रियमिति पूर्ववत् विशेषः इति किमर्थं वदति अत्र विशेषः कः? इन्द्रिये विशेषः कः? सर्वत्र उच्यते एव खलु। पृथिव्याम् इन्द्रियभेदेन वर्तते जले, इन्द्रियभेदेन वर्तते वायु, इन्द्रियभेदेन वर्तते सर्वत्र वर्तते खलु। विशेषः इत्यस्य कस्य कः अर्थः इत्युक्ते पूर्ववत् जलस्य वा पृथिव्यामेव इति वर्तते खलु। तदेव अत्र नास्ति। अत्र इन्द्रियं तु भिन्नः भवति। तत्र तु जले इन्द्रियं रसनं भवति। अत्र यो विशेषः तमाह इन्द्रियमध्ये। ननु चक्षुषः तेजसत्ते किं मानम् इति चेत् चक्षुः तेजसं परकीयस्पर्शाद्यव्यञ्जकत्वे सति परकीयरूपव्यञ्जकत्वात् प्रदीपवत् इति वदामः। पूर्वपक्षे वदति चक्षुषः तेजसत्वे किं प्रमाणम् अस्ति भवतः समीपे? प्रमाणं किं तेजसत्वम्? उष्णत्वं तु न प्रतीयते। चक्षुषि तेजस्त्वं वर्तते इति कथं वक्तुं शक्यते इत्युक्ते अनुमानेन साध्यते इति सिद्धान्तः वदति। चक्षुः इति पक्षः तेजसम् अस्माभिः साध्यं भवति। तस्य हेतुः कारणं किं भवति? परकीयस्पर्शादि अभ्यञ्जकत्वे सति परकीयरूपव्यञ्जकत्वात् इति कारणं। दृष्टान्तः प्रदीपवत् इति दत्तं। चक्षुः परकीयस्पर्शादि अभ्यञ्जकत्वं। चक्षुः परकीयरूपं व्यञ्जयति, परकीयस्पर्शं व्यञ्जयति वा? चक्षुः न व्यञ्जयति। अतः चक्षुः तेजसम् इत्युक्ते तत्र कारणं किं वदति? परकीयस्पर्शादि अभ्यञ्जकत्वे सति परकीयरूपव्यञ्जकत्वात्। परकीयरूपं तु चक्षुः पश्यत्येव खलु सर्वत्र रूपं। यदा प्रदीपज्वाले सर्वमपि वयं द्रष्टुं शक्नुमः। परकीयरूपस्य अभिव्यञ्जनं तत्र भवति। अतः परकीयस्पर्शादि अभ्यञ्जकत्वे सति परकीयरूपव्यञ्जकत्वात् प्रदीपवत् इति चक्षुषु तेजस्त्वं साध्यते एव। प्रदीपस्य स्वीयस्पर्शव्यञ्जकत्वात् अत्र दृष्टान्ते अतिव्याप्तिवारणाय प्रथमं परकीयेति। अत्र किमर्थं परकीय इति द्विवारम् उक्तम् इति। प्रथमपरकीयं किमर्थम् इत्युक्ते प्रदीपः इति दृष्टान्तः दत्तः खलु। प्रदीपः परकीयस्पर्शादि अभ्यञ्जकं भवति। परकीयस्पर्शं तु न ग्राह्यते, किन्तु स्वीयस्पर्शं तु वर्तते खलु। यदि दीपे अङ्गुलं क्षिपामः चेत् दहनं भवति खलु, उष्णः भवति खलु। अतः प्रदीपे स्वीयस्पर्शव्यञ्जकत्वं वर्तते खलु। अतः तद्वारणाय तत्र अतिव्याप्तिः स्यादिति वारणाय तत्र परकीयस्पर्शादि अभ्यञ्जकत्वम् इति परकीयं दत्तं।
परकीयस्पर्शादि अव्यञ्जकत्वं स्वीयस्पर्शस्य व्यञ्जकत्वमेव भवति प्रदीपम्। अतः प्रदीपवत् इति दृष्टान्ते उक्तकारणादेव अत्र परकीयस्पर्शादि अव्यञ्जकत्वे सति इति प्रथमसत्यं वयम् आवश्यकं भवति। अतः घटादेः स्वीयरूपव्यञ्जकत्वात् व्यभिचारवारणाय द्वितीयं परकीया इति किमर्थं तत्र वक्तव्यम् इत्युक्ते घटादेः यदि घटं स्वीकुर्मः पक्षे घटः स्वीयरूपं तु व्यञ्जयति, घटः स्वीयरूपं व्यञ्जयति खलु। अत्र परकीया इति न वदामः, चक्षुः तेजसं परकीय स्पर्शादि अव्यञ्जकत्वे सति रूपव्यञ्जकत्वात् इति वदामः। चक्षुः तेजसमेव घटः तेजसम् इति वदामः, घटः तेजसं परकीयस्पर्शादि अव्यञ्जकत्वे सति घटः परकीयस्पर्शं तु न व्यञ्जयति। अतः घटः तेजसं परकीयस्पर्शादि अव्यञ्जकत्वे सति परकीयरूपव्यञ्जकत्वात् घटे परकीयरूपव्यञ्जकत्वं वर्तते वा न वर्तते। अतः स्वीयरूपव्यञ्जकत्वं तु वर्तते। अतः स्वीयरूपव्यञ्जकत्वात् यदि परकीयं न वदामः, रूपव्यञ्जकत्वात् स्वीयरूपव्यञ्जकं घटे तु रूपं भवत्येव। अतः तत्र व्यभिचारः भवति। व्यभिचारः इत्युक्ते अनेकान्तिकः, अस्माभिः साधारणः दृष्टमेव। तत्र हेतुः भवति किन्तु साध्यं न भवति। यतः तत्र घटः तेजसं न भवति, स्वरूपव्यञ्जकत्वं हेतुः तु तत्र वर्तते। तत्र व्यभिचारं भवति इति कारणात् तत्रापि परकीयरूपव्यञ्जकत्वात् इति उक्तं। तदा अन्यदिति भवति अथवा प्रभायाः दृष्टान्तत्वसम्भवात् आद्यं परकीयेति न देयम्। अथवा यदि प्रदीपवत् इति दृष्टान्तं न दत्तं, प्रभा इति दृष्टान्तं दत्तं। प्रभा इत्युक्ते मन्दप्रकाशः, सूर्योदयसमये प्रकाशः उष्णः न भवति, उष्णत्वं तत्र न वर्तते, किन्तु परकीयरूपं सर्वरूपमपि प्रपञ्चे तत्र अभिव्यञ्जकं भवति प्रभायाः कारणात्। तदेव अथवा प्रभा इति दृष्टान्तं वदामः। चक्षुः तेजसं तदा वदामः चेत् तत्र परकीया इति पदस्य आवश्यकता नास्ति। यतः प्रभा स्वस्य स्पर्शस्यापि व्यञ्जकत्वं न भवति, तत्र उष्णत्वं किमपि न भवति इति कारणात् परकीया पदम् आवश्यकं न स्यात्। अतः चक्षुः तेजसं स्पर्शाद् व्यञ्जकत्वे सति परकीयरूपव्यञ्जकत्वात् प्रभावत् इति वक्तुं शक्यते। तदेव अनुष्याति। चक्षुस्सन्निकर्षे व्यभिचारवारणाय द्रव्यत्वं देयम् इति। चक्षुः सन्निकर्षे यदि चक्षुषा परकीयरूपव्यञ्जकं भवति, चक्षुः सन्निकर्षेण यदि घटं पश्यामः, चक्षुः सन्निकर्षेण तत्र घटस्य रूपं प्रतीयते खलु, तत्रापि व्यभिचारः स्यात्। अतः किं वदामः वयं, द्रव्यत्वे सति चक्षुः तेजसं द्रव्यत्वे सति स्पर्शादि अव्यञ्जकत्वे सति परकीयरूपव्यञ्जकत्वात् प्रभावत् इति वदामः वयं। तदा वदामः चेत् सन्निकर्षे द्रव्यत्वं नास्ति इति कारणात् तत्र व्यभिचारः न भवति इति तेजसेन्द्रियनिरूपणम्। इदानीं शरीरं भवति, इन्द्रियमिति भवति। इदानीं त्रिभेदेषु मध्ये, त्रिषु भेदेषु मध्ये शरीरेन्द्रियविषयभेदः विषयमस्ति अवशिष्टं, तदेव भवति विषयं दर्शयति। विषयं किम् इत्युक्ते वह्निरिति। वह्निः सुवर्णादिकम् अतः इत्युक्तं खलु विषयः, तदा वह्निरिति। न सुवर्णस्य तैजसत्वे किं मानम् इति चेत् न सुवर्णम् अस्ति खलु, सुवर्णं तेजसम् इत्यत्र प्रमाणं किमस्ति इति पूर्वपक्षस्य इति चेत् तदा न। सिद्धान्तवादी किं वदति, सुवर्णं तेजसम् अनुमानेन साधयति। सुवर्णं तेजसम् असति प्रतिबन्धके अत्यन्तानलसंयोगेऽपि अनुच्छिद्यमानधृतवत्वात् यन्नैवं तन्नैवं यथा प्रतिभीति व्यतिरेकव्याप्तिं तत्र दर्शयति। अस्माभिः दृष्टमेव अन्वयव्याप्ति व्यतिरेकव्याप्ति अस्माभिः दृष्टमेव। तत्र इदं सुवर्णं तेजसं, सुवर्णम् इति पक्षः तेजसं साधनीयं भवति। तस्य कारणं हेतुः असति प्रतिबन्धके अत्यन्त अनलसंयोगेऽपि अनुच्छिद्यमानधृतवत्वात् इति तत्र हेतुः।
तत्र दृष्टान्तः किमपि नास्ति। तेजसं सुवर्णं तेजसं या रजतं तेजसं, किन्तु दृष्टान्तेन अन्यद् वक्तुं तत्र न शक्यते इति कारणात् व्यतिरेकेण वदति। यत्र व्यतिरेकेण व्यतिरेकव्याप्तिं दर्शयति दृष्टान्ते, तत्र तत्र यन्नैवं तन्नैवम् इति वदन्ति। तदा यन्नैवं तन्नैवम् इत्युक्ते किं भवति? यत्र यत्र असति प्रतिबन्धके अत्यन्त अनलः संयोगेपि अनुच्छिद्यमानधृतवत्वाभावः तत्र तत्र तेजसत्वाभावः इति व्यतिरेकव्याप्तिं तत्र दृष्टान्तेन दत्तमस्ति। यदा पृथिवी इति न च अप्रयोजकम्। अत्र तु अनुकूलतर्कं नास्ति खलु। अप्रयोजकम् इत्युक्ते व्यभिचारशङ्का निवर्तकतर्कः अत्र किमस्ति इति पूर्वपक्षस्य वादः। तदा सिद्धान्तवादी किं वदति? पृथिवीद्रवत्वस्य जन्यजलद्रवत्वस्य च अत्यन्त अग्निसंयोगनाश्यत्वात् इति सुवर्णं तेजसं अत्यन्त अनलसंयोगे अपि अत्यन्त तीव्र अनलसंयोगे यदि सुवर्णं क्षिपामः भर्जने तत्र पात्रे कपाले क्षिपामः तदापि तत्र अत्यन्त अनलसंयोगे द्रवत्वं भवति, किन्तु अनुच्छिद्यमानत्वं तत्र वर्तते। तत्र किञ्चिदपि अविनाश्यं भवति इत्युक्ते किञ्चिदपि तत्र नाशं न भवति। तदेव यावत् स्थाप्यते तावत् तथा वर्तते एव सुवर्णम्। अतः द्रवत्वरूपे सुवर्णं तत्र द्रवत्वरूपसुवर्णस्य तत्र हानिः किञ्चिदपि न भवति, तावदेव भवति इति वक्तुमेव अनुच्छिद्यमानत्वम् इति उक्तं। तत्र एवम् उक्तत्वात् किं वदति? अनुच्छिद्यमानधृतवत्वात् तत्र तु अनुकूलतर्कः नास्ति इति पूर्वपक्षः वदति। पृथिवीद्रव्य यदि पृथिवीद्रवत्वं तत्र वर्तते, अन्यथा जन्यजलद्रवत्वं, यतः परमाणुजलत्वं तु नित्यः, तत्र नाशः न स्यात्, अतः जन्यजलत्वं जलद्रवत्वम् इति उक्तं। पृथिवीजलत्वं पृथिवीद्रवत्वं वा जन्यजलद्रवत्वं वा अत्यन्त अग्निसंयोगसमये यदि सुवर्णे पृथिवीत्वं वर्तते, अत्यन्त या जलत्वं वर्तते, जलत्वद्रवत्वं वर्तते, जलरूपद्रवत्वं वर्तते, जन्यजलद्रवत्वं वर्तते, अन्यथा पृथिवीद्रवत्वं वर्तते चेत् अत्यन्त अनलसंयोगे तस्य नाशः भवेत्। यदि जलं स्थापयामः अत्यन्त अनलसंयोगे जलं तु नश्यत्येव खलु। अतः तदेव पृथिव्यामपि घृतादौ नैमित्तिकद्रवत्वं वर्तते खलु। घृतं स्थापयामः अत्यन्त अनलसंयोगे किञ्चित् समयानन्तरं नश्यत्येव। अत्र सुवर्णस्य नाशः न स्यात् इति कारणात् सः पृथिव्यां नास्ति इत्युक्ते पार्थिवं नास्ति, जलीयमपि नास्ति इति वदति। अतः तेजसे एव तस्य अन्तर्भावः इति। अन्यत्रापि तत्र अन्तर्भावः न भवति, वायोपि न भवति, एवम् आकाशादिषु अपि न भवति। अतः तेजसः तत्र सिद्धिः, अतः सुवर्णे तेजसं सिद्ध्यति इति तदा किं पूर्वपक्षवादी भवति? न पीत्मगुरुत्वाश्रयस्यापि तदानीं घृतात्वात् न व्यभिचारः इति भवान् वदति। यदि तत्र पृथिवीद्रवत्वम् अस्ति, अन्यथा जन्यजलद्रवत्वम् अस्ति, तस्य नाशः स्यात् अत्यन्त अनलसंयोगे इति भवन्तः वदन्ति खलु। सुवर्णे पीतिमवर्णः पार्थिवभागः, पीतवर्णः कुत्र वर्तते? पृथिव्यामेव वर्तते। गुरुत्वाश्रयः यदि सुवर्णं क्षिपामः चेत् अतः पतति खलु, गुरुत्वाश्रयं तत्र वर्तते खलु, गुरुत्वाश्रयमपि तत्र वर्तते। पृथिवीभागः गुरुत्वाश्रयं पीतिमाश्रयमपि तत्र वर्तते, तदपि सुवर्णेन अत्यन्त अनलसंयोगत्वे सति तस्य नाशः स्यात् वा? नाशः तु न स्यात्। तदनन्तरमपि तदेव गुरुत्वाश्रयः तत्र वर्तते, पीतवर्णः वर्तते एव खलु। भवान् वदति यदि पृथिवीभागस्य नाशः, तत्र पृथिवीद्रवत्वस्य नाशः भवति इति, अत्र तु न नाशः अस्ति खलु इति तस्य वादः। ननु पीतिमगुरुत्वाश्रयस्यापि तदानीं तेन व्यभिचारः खलु,
तत्र व्यभिचारः भवति खलु। व्यभिचारः इत्युक्ते हेतुरस्तु तत्र साध्यं मास्तु इति। प्रतिबन्धके अत्यन्त असति प्रतिबन्धके अत्यन्त अनलसंयोगेपि अनुच्छिद्यमान धृतवत्वा भवतु, किन्तु तत्र तेजसत्वं मास्तु इति तत्र व्यभिचारः भवति। इत्युक्ते असति प्रतिबन्धके इत्यपि तत्र उक्तं। यदि प्रतिबन्धकः न भवेत् इति चेत् अत्र तदापि तत्र जलमध्यस्थ मसीक्षोधवत् तस्य अधृतत्वात् इति चेत् न। यला जलमध्यस्थ मसीक्षोधवत् तस्य अधृतत्वात्, यदि मसीक्षोधः इत्युक्ते तत् इङ्क् वर्तते खलु, तस्य चूर्णम् अस्ति, मसीचूर्णम् अस्ति, तस्य यदा जलमध्ये स्थापयामः तत्र पृथ्वीत्वभागः मसीचूर्णम् अस्ति, तत्र द्रवत्वं जलीयम् अस्ति, विजातीयम् अस्ति, विजातीयद्रव्यं। विजातीयद्रव्ये यदा क्षिपामः तथापि तस्य पार्थिवकणाः प्रत्येकतया दृश्यन्ते एव तत्र। तस्य द्रवत्वं न भवति। यद्यपि नीलरूपं द्रवं तत्र वर्तते, तत्र पार्थिवभागः तु द्रवत्वरूपेण न परिवर्तनं भवति, तदैव स्यात्, यतः तत्र विजातीयद्रव्येण संयोगः अस्ति इति। अपरे तु प्रीतिमाश्रयस्य अत्यन्त अग्निसंयोगेपि पूर्वरूप अपरावृत्तिदर्शनात् तत् प्रतिबन्धकं विजातीयद्रवद्रव्यं कल्प्यते। अपरे तु अन्ये किं वदन्ति, प्रीतिम आश्रयस्य इत्युक्ते पीतवर्णः अस्ति खलु सुवर्णं, तस्य अत्यन्त अग्निसंयोगे अपि पूर्वरूप अपरावृत्तिदर्शनात्। पृथिव्यां पाकम् अस्ति खलु, यदि अत्यन्त विजातीयतेजसंयोगः अत्र वर्तते खलु, तेजसः संयोगः वर्तते खलु, तस्य पीतिमवर्णस्य पाकजरूपेण रूपपरिवर्तनं स्याद्वा इति चेत् न भवति। पूर्वरूप अपरावृत्तिदर्शनात्, पूर्वरूपं यद् वर्तते तदेव वर्तते, अपररूपस्य दर्शनं न भवति खलु तत्र। अत्र तत् प्रतिबन्धकं, तस्य प्रतिबन्धकं किमर्थकम् इति स्यात्, विजातीयद्रवद्रव्यं कल्प्यते। तत्र विजातीयद्रवद्रव्यं वर्तते, यतः तेजसः द्रव्यं सुवर्णस्य द्रव्यं वर्तते, तेन संयुक्तः भवति तस्य पृथ्वीभागस्य पीतमवर्णस्य, अतः विजातीयद्रवद्रव्यत्वं तत्र प्रतिबन्धकः भवति, अतः रूपस्य परावृत्तिः न भवति, तदेव रूपं वर्तते। तथा हि अत्यन्त अग्निसंयोगी पीतिमगुरुत्वाश्रयः विजातीयरूपप्रतिबन्धकद्रवद्रव्यसंयुक्तः अत्यन्त अग्निसंयोगे सत्यपि पूर्वरूपविजातीयरूप अनधिकरणपार्थिवत्वात् जलमध्यस्थपीतपटवत्। तेव अत्यन्त अग्निसंयोगी अत्यन्त अनलसंयोगे वर्तते, पीतिमत्वमपि वर्तते, पीतवर्णः अपि वर्तते, गुरुत्वाश्रयः अपि वर्तते। विजातीयरूपप्रतिबन्धकद्रवद्रव्यसंयुक्तः, विजातीयरूपद्रवं किं भवति, तेजसद्रवं तत्र वर्तते खलु, तेन संयुक्तः भवति। तदा अत्यन्त अग्निसंयोगे सत्यपि तस्य पूर्वरूप विजातीयरूप अनधिकरणपार्थिवत्वात् अन्यरूपस्य अनधिकरणत्वं तत्र वर्तते, पूर्वरूपमेव वर्तते। यदा जलमध्यस्थपीतपटवत्, इति अत्यन्त अनलसंयोगे अपि जलं क्षिपामः, तस्य मध्ये पीतवस्त्रं क्षिपामः, किञ्चित् पीतवस्त्रं पीतवर्णमेव भवति, तत्र पीतवर्णस्य रूपपरिवर्तनं न भवति, यावत्पर्यन्तं जलं तत्र वर्तते। यदि जलनाशादनन्तरं पटस्यापि नाशः भवेत्। तद्वदेव अत्रापि विजातीयतेजोद्रवसंयुक्ते तत्र पीतवर्णः गुरुत्वाश्रयः अपि असति प्रतिबन्धके इति तदेव उपरि उक्तम्। अत्र प्रतिबन्धकम् अस्ति इति कारणात् रूपपरिवर्तनं न स्यात् इति ग्रन्थकारस्य अभिप्रायः। धन्यवादाः।